मातृभाषा आधारित बहुभाषावादः नाम किम्? प्रथम प्रश्न वर्तते मातृभाषा आधारित बहुभाषावाद नाम किम्? केवलं मातृभाषायाः अधिगमः, मातृभाषा माध्यमेन अधिगमः, प्रथमं मातृभाषायाः अधिगमः तदनन्तरम् अधिकानां भाषाणां योगः, अनेकभाषाणां विदेशीभाषाणां मातृभाषारूपेण अध्ययनं। प्रश्नं किञ्चित् सामान्यरूपेण अहं बोधयामि। अत्र मातृभाषा आधारित बहुभाषावादः, मातृभाषा आधारित अर्थात मातृभाषा माध्यमेन, बहुभाषावाद अर्थात अन्य भाषाणां ज्ञानं, मातृभाषा माध्यमेन अन्य भाषाणां ज्ञानम् इत्युक्ते किं भवति? अत्र समीचीन उत्तरं भवति मातृभाषायाः अधिगमः भवति, द्वितीय अन्यभाषाणां योगः तत्र भवति। अर्थात प्रारम्भिकसमये मातृभाषायाः ज्ञानस्य आवश्यकता भवति, द्वितीये अन्यभाषाणां योगः तत्र भवति। यद् विद्यालयस्तरे एव वयं पश्यामः, प्रारम्भिकसमये मातृभाषा भवति, अनन्तरं द्वितीयभाषा तृतीयभाषारूपेण अन्या भाषा अपि भवन्ति। अग्रिमं प्रश्नं प्रति गच्छामः। द्वितीयं प्रश्नमस्ति विद्यालयी भाषा शिक्षा नीति एजुकेशन पॉलिसी, अर्थात विद्यालय शिक्षा नीति, विद्यालय भाषा शिक्षा नीति इत्युक्ते किं? सरलः भवति। बहुभाषी शिक्षा इति, शिक्षायां भाषा इति, मातृभाषा आधारित बहुभाषावादः इति, त्रिभाषासूत्रम् इति। विद्यालये कीदृशी भाषा नीति चलति इति प्रश्नः अस्ति। विद्यालयस्तरे त्रिभाषासूत्रं चलति, अतः अत्र सम्यक् उत्तरं भवति त्रिभाषासूत्रम् इति। विद्यालय भाषा शिक्षा नीति अर्थात त्रिभाषासूत्रम्। परवर्ती प्रश्न अस्ति समुच्चय भाषा उपागमः अस्ति, होल लैंग्वेज अप्रोच, क्षम्यः, विद्यार्थीनां भाषा अधिगमः भवति अक्षरध्वनीनां ज्ञानात् अनन्तरं शब्दानां शब्दसमूहानां वाक्यानां च ज्ञानेन इति अवधारणा। विद्यार्थीनां भाषा अधिगमः भाषिकखण्डेभ्यः अनन्तरं ते वर्णानाम् अक्षराणां च बोधः कुर्वन्ति इति अवधारणा। भाषा अधिगमस्य आरम्भः भवति लघुतमेन एककेन वर्णमालायाः अक्षरेण इति अवधारणा। सर्वा भाषा समानमार्गेण एव अधिगम्यन्ते इति अवधारणा। पुनरेकवारं वदामि, समुच्चय भाषा उपागमः अर्थात समानरूपेण भाषा उपगमः इत्युक्ते किम् इति प्रश्नः अस्ति। अत्र समीचीन उत्तरं भवति विद्यार्थीनां भाषा अधिगमः भाषिकखण्डेभ्यः अनन्तरं ते वर्णानाम् अक्षराणां च बोधं कुर्वन्ति इति अवधारणा। प्रश्नः अस्ति अर्थात प्रारम्भिकसमये बालाः लघुछात्राः किं कुर्वन्ति? भाषा अधिगमः भाषाखण्डेभ्यः अर्थात भाषायाः एकमेकं खण्डं ते प्रारम्भिकसमये जानन्ति, अनन्तरं वर्णानाम् अनन्तरम् अक्षराणां च बोधं तेषां भवति। अर्थात बाल्यकाले यदा वयं या कापि भाषां पठितवन्तः तां भाषां कथं पठितवन्तः इत्युक्ते अत्र प्रारम्भिकसमये अस्माकम् आसीत् यथा अ इति वर्णं यदा वयं पठितवन्तः तदा भाषिकखण्ड इति सम्पूर्णम् अ न पठितवन्तः। भाषिकखण्ड अर्थात् अर्धं, तद् पुनरेकवारम् अर्धम्, इदानीम् अर्धे एकं, पुनश्च रेखा, अनन्तरम् एतत् स्थापितवन्तः। इदानीम् उक्तवन्तः एतद् भवति अ इति। तदनन्तरम् अ इति वर्णस्य ज्ञानात् परम् अलेखनात् परम् आ इति लिखन्तु, एवं किञ्चित् नियमः आसीत्। अतः प्रारम्भिकसमये भाषिकखण्ड इत्युक्ते भाषायाः खण्ड, एतद् भवति भाषिकखण्ड। अनन्तरं भाषा अर्थात् एकः वर्णः, वर्णात् परं शब्दः, एवं प्रकारेण भाषिकखण्ड अर्थात् वर्णस्य खण्ड, वर्णः, अनन्तरं शब्दः, एवं प्रकारेण जनाः भाषाम् अवगच्छन्ति इति अत्र प्रश्नः अस्ति। अत्र सम्यक् उत्तरमासीत् द्वितीयः इति। अग्रे गच्छामः। भाषा अधिगमार्थं कण्ठस्थीकरणम् अङ्गरूपेण भाषाशिक्षणस्य कः उपागमः स्वीकरोति? भाषा अधिगमार्थं कण्ठस्थीकरणम् अङ्गरूपेण भाषाशिक्षणस्य कः उपागमः स्वीकरोति? संरचनात्मक उपागमः, व्याकरण अनुवाद पद्धति, संप्रेषणात्मक उपागमः, संपूर्ण शारीरिक प्रतिक्रिया। अत्र सम्यक् उत्तरं जो जानन्ति कमेंट बॉक्स मध्ये लिखन्तु एव। भाषा अधिगमार्थं कण्ठस्थीकरणस्य अङ्गरूपेण
कण्ठस्थीकरणस्य अङ्गः कः भवति? अत्र सम्यक् उत्तरं भवति व्याकरण अनुवादपद्धति। व्याकरण अनुवादपद्धत्यानुगुणम् अत्र कण्ठस्थीकरणम् एकः अङ्गरूपेण अत्र स्वीकुर्वन्ति। अतः अत्र सम्यक् उत्तरं भवति व्याकरण अनुवादपद्धति। अनुवादपद्धतिद्वारा केवलं वयं न अवगच्छामः तथा किमपि, केवलम् अत्र वयं रटनं कुर्मः। अतः व्याकरण अनुवादपद्धति कण्ठस्थीकरणस्य अङ्गरूपेण एकः स्वीकरणं भवति। यथा आङ्ग्लभाषां वयं कण्ठस्थीकरणं कुर्मः। परवर्ती प्रश्नः अस्ति, काव्या एका भाषाशिक्षिका अस्ति। सा विषयम् अनुगुणं छात्रान् शब्दानाम् आरोहणं कर्तुं तेषां सहगामी शब्दानां च आरोहणं कर्तुं छात्रान् निर्दिशति। एषा योजना वा पद्धतिः ज्ञायते। भवन्तः द्रष्टुम् अर्हन्ति CBT परीक्षा ओडिशायाः यदा आसीत् तत्रापि एतादृशाः प्रश्नाः बहवः आसन्। अर्थात् सम्पूर्ण प्रश्नपत्रं 90-200 वर्षम् एव अनुगुणं कृतवान् इति वयं वक्तुं शक्नुमः। काव्ये एका का अस्ति, भाषाशिक्षिका अस्ति। सा विषय अनुगुणं शब्दानाम् आरोहणं कर्तुं तेषां सहगामी शब्दानां शब्द पुनश्च सहगामी शब्दविषये किञ्चित् स्पष्टताम् अत्र करोमि। पश्यन्तु, एकः शब्दः अस्ति, क्रियापदं वक्तुम् अर्हन्ति, चलति इति एकः पदः भवति, चलति शब्दस्य सहगामी शब्दः प्रचलति, एवं प्रकारेण भवति। अतः शब्दः पुनश्च तस्य सहगामी शब्दः इत्युक्ते अस्माकं ज्ञानं भवेत् एव। क्षम्यताम्, अयं प्रश्नः आसीत्। काव्ये एका भाषाशिक्षिका अस्ति। सा विषयानुगुणं छात्राणाम् आरोहणं कर्तुं सहगामी शब्दानां, शब्दः इत्युक्ते सामान्यशब्दः, सहगामी शब्दः इत्युक्ते तत्र उपसर्गाणां यदा नियुक्तिः भवति तदा सहगामी शब्दः भवति एव। एतादृशी पद्धतिः कीदृशी पद्धतिः भवति? विन्यास इति, शब्दजाल इति, शब्दक्रीडा इति, शब्दनिर्माणः इति। सम्यक् उत्तरं ये जानन्ति वक्तुमपि अर्हन्ति। अत्र सम्यक् उत्तरं भवति विन्यासः इति। अर्थात् शब्दानां विच्छेदं कृत्वा तस्य ज्ञानं यत्र प्राप्तं भवति तादृशी विधि विन्यासविधिः इति उच्यते। अग्रे गच्छामः। परवर्ती प्रश्नः अस्ति, छात्राणां भाषादक्षतायाः परीक्षणं कर्तुं शिक्षिका तत् रिक्तस्थानं पूरयितुं छात्रान् निर्दिशति। एकं प्रश्नपत्रं प्रस्तौति। तस्मिन् सा प्रत्येकं पञ्चमं पदं प्रत्याहृत्य एकं परिच्छेदं ददाति। छात्रां पञ्चमम् एवं प्रकारकः परीक्षाविधिः ज्ञायते। अर्थात् किं करोति? छात्राणां भाषादक्षता निमित्तम् एका का अस्ति, किं करोति? परीक्षणं करोति। परीक्षासमये एकं प्रश्नपत्रस्य निर्माणं करोति, यत्र पञ्चमं पदं रिक्तं भवति, तद् परिच्छेदं पूरयितुं ददाति। अर्थात् पेसेज् कम्प्लीट् निमित्तं ददाति। तादृशी परीक्षायाः नाम किम्? अवबोधपूर्वकं पठनम् इति, शब्दज्ञानपरीक्षा इति, शून्यस्थानपूरणम् इति, क्लोज् परीक्षा इति। अत्र सम्यक् उत्तरं भवति क्लोज् परीक्षा इति। क्लोज् परीक्षायाः उदाहरणं पश्यन्तु। अत्र एतत् भवति क्लोज् परीक्षा। एकः अनुच्छेदः शिक्षकः ददाति, पश्यन्तु। अनन्तरं प्रत्येकस्य एकमेकं वर्णं स त्यजति। तद्वर्णं क्षम्यतां, तत् शब्दं त्यजति। तदेव पूरणाय छात्रान् सः निर्दिशति। इदानीं छात्राः तद् पूरयन्ति। एतादृशी परीक्षा भवति क्लोज् परीक्षा। यद् छात्राणां भाषाज्ञानं सामान्यरूपेण वर्धनं भवति, सामान्यव्याकरणज्ञानं भवति, तस्मिन् काले एव एतादृशी परीक्षा शिक्षकेन आयोज्यते। अस्तु, अग्रे इदानीं गच्छामः। अनन्तरं सम्भाषणसमये उचितेन उच्चारणेन सह उचितशब्दानां समुचितक्रमेण प्रयोगः। सम्भाषण इत्युक्ते भाषा वार्तालापकाले उचितेन उच्चारणेन सह, अर्थात् सम्यक् उच्चारणेन सह उचितशब्दानां समुचितक्रमेण प्रयोगः। प्रत्येकस्य शब्दस्य सम्यक् रूपेण प्रयोगः किं कथ्यते इति प्रश्नः अस्ति। संकेतभाषा, सम्भाषणप्रक्रिया, भाषाव्यापारः, प्रयोगाधारितभाषाः इति। अत्र सम्यक् उत्तरं भवति सम्भाषणप्रक्रिया। सम्भाषणसम्बन्धी अस्ति, अतः सम्यक् उत्तरं भवति सम्भाषणप्रक्रिया। सम्भाषणसमये उचित उच्चारणेन सह यदा उचितशब्दानां वयं समुचितप्रयोगं कुर्मः तदा सा भवति सम्भाषणप्रक्रिया।
परवर्ती प्रश्न अस्ति कथाकथनम् एकं शिक्षणशास्त्रीयम् उपकरणम् अस्ति तस्य उपयोगः क्रियते। कथाकथनम् इत्युक्ते भाषणं, कथाकथनम् इत्युक्ते कथा इत्युक्ते तु जानीमः वयं स्टोरी भवति। कथाकथनम् एकं शिक्षणशास्त्रीयम् उपकरणम् अस्ति, तस्य उपयोगः वयं कुत्र कुर्मः, अर्थात् स्टोरी वयं कुत्र वदामः। श्रवणगतिविधिः इति छात्रान् नियोजयितुं, छात्राणां सम्भाषणकौशलस्य विकासार्थं, भाषासाहित्यकौशलस्य विकासार्थं, कक्षायाम् अनुशासनं पालयितुं। चत्वारः विकल्पाः सन्ति, ये सम्यक् उत्तरं जानन्ति वक्तुम् एव। अत्र सम्यक् उत्तरं भवति भाषासाहित्यकौशलस्य विकासार्थं। छात्राणां भाषासाहित्यज्ञानं कियत् अस्ति, साहित्यज्ञानप्राप्तिनिमित्तं वयं कथाकथनम् इति सत्रं तत्र चालयामः। परवर्ती प्रश्नं प्रति गच्छामः। ससन्दर्भव्याकरणं। ससन्दर्भव्याकरणम् इत्युक्ते किम्? पुनः पुनः अभ्यासबलेन व्याकरणस्य अधिगमनं, पूर्वं रूपाणां ज्ञानम् अनन्तरं प्रयोगम् इति प्रवृत्तिः, स्वाभाविकी भाषायाः उदाहरणेषु रूपाणां परिचयः तथा च सन्दर्भे तेषाम् अध्ययनम्। व्यवस्थितसंरचनामाध्यमेन रूपाणाम् अधिगमनं येन विद्यार्थी क्रमशः विकासः प्राप्नोति। चत्वारः विकल्पाः सन्ति, ये जानन्ति वक्तुम् अर्हन्ति। लैंग्वेज इन कॉन्टेक्स्ट इत्युक्ते किं? ससन्दर्भव्याकरणम् अर्थात् विषयभित्तिक सन्दर्भभित्तिक व्याकरणम्। अत्र सम्यक् उत्तरं भवति स्वाभाविकभाषायाः उदाहरणेषु रूपाणां परिचयः तथा च सन्दर्भे तेषाम् अध्ययनं। सामान्यरूपेण यथा सम्भाषणकाले वयं पाठयामः, तत्र वयं व्याकरणं कथं पाठयामः, अस्माकं व्यवहारे ये शब्दाः सन्ति तेषामेव प्रयोगं कृत्वा तत्र वयं प्रत्येकस्य शब्दस्य परिचयं कुर्मः, तदेव भवति ससन्दर्भव्याकरणम् इति। अग्रिमः प्रश्नः अस्ति अधोलिखितेषु कस्य कौशलस्य विकासार्थं लेखनम् इत्यस्मिन् ग्रहणं न भवेत्। अर्थात् लेखनस्य कस्य कौशलस्य विकासार्थं लेखनस्य आवश्यकता नास्ति। व्याख्यानसमये टिप्पणीसङ्केतलेखनं, टिप्पणीसङ्कलनं, पठनसमये टिप्पणीलेखनं, सारांशलेखनं, कस्यचित् कार्यक्रमस्य कृते योजनापत्रलेखनम्, एवं प्रकारेण चत्वारः विकल्पाः सन्ति अत्र। अर्थात् कुत्र लेखनस्य आवश्यकता नित्यान्तं न भवति। सम्यक् उत्तरम् अत्र भवति कस्यचित् कार्यक्रमस्य कृते यदा वयं योजनापत्रं लेखनं कुर्मः तदा वयं किं कुर्मः, अस्माकं लेखनं नित्यन्तम् आवश्यकम् इति बाध्यता नास्ति। हाँ, व्याख्यानसमये व्याख्यानस्य प्रत्येकम् अंशं वयं स्वीकर्तुं लेखितुम् अर्हामः। पठनसमये अपि नोट् मेकिङ्ग् वयं कुर्मः एव, सारांशलेखनमपि कुर्मः। अतः अत्र सम्यक् उत्तरं भवति कस्यचित् कार्यक्रमस्य कृते यदा योजनापत्रं वयं लिखामः तदा लेखनम् अत्यावश्यकं न भवति। परवर्ती प्रश्नः अस्ति पाठ्यपुस्तकनिर्मातर वृत्तपत्रं पत्रिकादि मूललेखेभ्यः पाठान् कविता वर्णनानि समाहृत्य पाठ्यपुस्तकेषु नियोजयन्ति, किमर्थम्? तेषु विश्वसनीया स्वाभाविकी च भाषा विद्यते, पाठ्यपुस्तकनिर्मातृभ्यः तानि रोचन्ते, अभ्यासप्रश्नानां निर्माणे तेषाम् उपयोगिता भवति, तानि पठनार्थम् उपयोगिनी भवन्ति। एवं प्रकारेण चत्वारि विकल्पाः अत्र सन्ति। सामान्यरूपेण वदामि, ये खलु पाठ्यपुस्तकस्य निर्माणं करोति, अर्थात् ये सिलेबस् मध्ये भवन्ति, ये पाठ्यपुस्तकस्य निर्माणं कुर्वन्ति, ते यदा कदापि कुर्वन्ति तदा वृत्तपत्रम् अर्थात् यद् अस्माकं किं भवति पत्रमिति चिन्तयन्तु, पत्रिकामिति पत्रिकां भवतु, तेषु एकमेकं लेखान् अपि ते लेखः भवतु, अर्थात् न्यूस् पेपर् मध्ये यद् आर्टिकल् आगच्छति तद् आनीय किं कुर्वन्ति, पुस्तकेषु स्थापयन्ति। तस्य कारणं किम्? तस्य कारणं भवति ये खलु साहित्यिकाः भवन्ति ते न्यूस् पेपर् मध्ये लिखन्ति, पत्रिकासु लिखन्ति, तद् कारणात् एव ते किं कुर्वन्ति, तत्र भाषा अपि तथैव भवति। अतः तेषु स्वाभाविकी च भाषा विद्यते। अतः पत्रिकासु या भाषा भवति सा भाषा अत्यन्त उपयोगी भाषा भवति, छात्रा उपयोगी भाषा। अतः तस्य प्रयोगं ते तत्र कुर्वन्ति, पुस्तकेषु कुर्वन्ति। अत्र सम्यक् उत्तरं प्रथमविकल्पे भवति। परवर्ती शिक्षक एकं पाठं स्वगत्या पठति,
विद्यार्थिनः गृहेषु अत्र स्वगृहेषु इति अभवत् स्वगृहेषु विभज्य क्षम्यतां समूहेषु इति समूहेषु स्थाने स्वगृहेषु अभवत् अत्र समूहेषु विभज्य मुख्यबिन्दून् आदाय पाठस्य पुनः निर्माणं कुर्वन्ति एवं विधं कार्यम् अस्ति। सामान्यरूपेण पुनरेकवारं वदामि शिक्षकः एकं पाठं स्वगत्या स्वस्वरानुसारं पठति तदनु छात्राः समूहेषु विभाजनं भूत्वा मुख्यबिन्दुम् आधृत्य पाठस्य पुनः निर्माणं कुर्वन्ति एवं विधं कार्यम् अस्ति। कीदृशं कार्यं श्रुतलेखः व्याकरणश्रुतलेखः कार्यस्य पुनर्लेखनं पारस्परिकश्रुतलेखः। अत्र सम्यक् उत्तरं भवति व्याकरणश्रुतलेखः इति अर्थात् अत्र यः शिक्षकः किं करोति समूहेषु विभज्य मुख्यबिन्दून् आधृत्य पाठस्य निर्माणं करोति अनन्तरं छात्राः एतद् भिन्नरूपेण यदा लिखन्ति तदेव भवति व्याकरणश्रुतलेखः इति। परवर्ती प्रश्नं प्रति गच्छामः। प्रथमभाषाविकासः साधारणतया ज्ञायते अधिगम इति अधिग्रहणम् इति परिवर्धनम् इति संज्ञानम् इति। उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। प्रथमभाषाविकासः साधारणतया ज्ञायते अधिग्रहणम् इति अर्थात् प्रारम्भिकसमये वयं यत् स्वीकुर्मः तद् किं भवति अधिग्रहणं भवति। अधिगमः तु अन्ते एव भवति यदा व्यवहारं कुर्मः तदा अधिगमं भवति किन्तु प्रारम्भिकसमये यद् वयं स्वीकुर्मः तद् भवति अधिग्रहणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। कस्यचित् शिक्षिकायाः कक्षायां छात्राणां मातृभाषा विभिन्ना सन्ति सा प्रत्येकं छात्रं स्वस्वभाषया परस्परम् अभिवादयितुं निर्दिशति। प्रतिदिनं छात्रः विभिन्नभाषाणां शब्दैः परिचयार्थं प्रयत्नशीलाः भवन्ति। एवं शिक्षिका साधनरूपेण अधोलिखितेषु कथमम् आश्रयति। बहुभाषिकछात्रयुक्त कक्षा अस्ति अर्थात् वयं बहुभाषिकछात्राः कुत्र भवन्ति केन्द्रीयविद्यालयेषु नवोदयविद्यालयेषु तत्रैव बहुभाषिकछात्राः सन्ति। तत्र किं भवति ये अस्माकं छात्राः सन्ति ते भिन्नभिन्नभाषां जानन्ति अतः शिक्षिका गत्वा तत्र प्रत्येकं छात्रं स्वमातृभाषया अन्यम् एकं छात्रम् अभिवादनम् अर्थात् जन्मदिनस्य अभिनन्दनं भवतु अथवा सुप्रभातं सुमध्याह्नम् एतत् सर्वं वक्तुं सः आदेशं ददाति। तथैव प्रत्येकः छात्रः प्रतिदिनं तेषां कृते नूतनस्य शब्दस्य अपि ज्ञानं प्रदानं कुर्वन्ति। एवं शिक्षिका साधनरूपेण अधोलिखिते कथम् आश्रयति। एवं प्रकारेण शिक्षिका कं साधनरूपेण आश्रयति। संसाधनरूपेण बहुभाषावादः बहुभाषिकता योजनारूपेण विभिन्नता भाषैकवादः एवं प्रकारेण चत्वारः विकल्पाः सन्ति। ये सम्यक् उत्तरं जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति संसाधनरूपेण बहुभाषावादः। स संसाधनार्थात् माध्यमरूपेण बहुभाषावादमेव आश्रयति। बहुभाषा अर्थात् विभिन्नभाषाणां प्रयोगः भवति। विद्यार्थिभ्यः एकस्य भाषायाः परिचयार्थं कथमं मार्गः न समुचितः। एकस्य भाषायाः परिचयार्थं कस्य मार्गः न समुचितः। अत्यन्त उपासककविताभिः गीतैः च शब्दः लघुवाक्यैः च वर्णमालायाः अक्षराणां शिक्षणेन मौखिक श्राविक आदानप्रदानद्वारा। अत्र सम्यक् उत्तरं भवति वर्णमालायाः अक्षराणां शिक्षणेन। विद्यार्थिभ्यः एकस्य भाषायाः परिचयार्थं सम्यक् मार्गः किं भवति वर्णमालायाः ज्ञानं तदनन्तरम् अक्षराणां ज्ञानमेव समुचितः भवति। यतोहि भाषाशिक्षणाय यदि वयं गीतः कविता वयं दद्मः तर्हि सः कदापि भाषां शिक्षां ग्रहीतुं न समर्थः भवति। अतः क्षम्यतां समर्थः भवति एव किन्तु वर्णमालायाः अक्षराणां यदि साक्षात् वयं शिक्षां दद्मः तर्हि सः कदापि भाषां शिक्षां ग्रहीतुं समर्थः न भवति। विद्यार्थीनां श्रवणकौशलस्य आकलनं कर्तुं शक्यते। विद्यार्थीनां श्रवणकौशलस्य आकलनं कथं वयं आकलनं कर्तुं शक्यते। प्रतिदिनं पुनः पुनः अभ्यासद्वारा कथायाः वर्णनं कृत्वा तदुपरि बौद्धपरकप्रश्नैः अधिकमौनवाचनार्थम् अवसरप्रदानेन छात्राणां भ्रमणार्थं बहिर्नीत्वा। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। विद्यार्थिनः श्रवणकौशलस्य आकलनं श्रवणकौशलसम्पर्कितः भवति
कथयः वर्णनं कृत्वा, कथयः वर्णनमेव श्रवणकौशलेन सह सम्पर्किता अस्ति, अतः श्रवणकौशलस्य विकासार्थं कथयः वर्णनं कृत्वा तदुपरि बोधपरकप्रश्ने एव वयं तेषां ज्ञानस्य आकलनं कर्तुं शक्नुमः। पठनस्य प्रारम्भिकस्थितिः शिक्षकध्यानं दधात्। पठनस्य प्रारम्भिकस्थितिः भाषायाः वर्णमालायाः कण्ठस्थीकरणे, पठनस्य प्रभावे, अक्षरध्वनिसमन्वये, पठनस्य शुद्धतायां। भाषायाः वर्णमालायाः कण्ठस्थीकरणं तु कदापि न भवति। भाषाशिक्षणाय कण्ठस्थीकरणस्य आवश्यकता एव नास्ति। द्वितीये सः कदापि भाषां नाम पठनसमये पठनस्य प्रवाहं दृष्ट्वा तस्य प्रारम्भिककाले सः कः अपि कदापि पठनं प्रवाहेण वक्तुं न समर्थ। अतः सम्यक् उत्तरम् अत्र भवति अक्षर पुनश्च ध्वनीनां समन्वये सः कथं प्रत्येकम् अक्षरं वदति पुनश्च कथं प्रत्येकस्य अक्षरस्य उच्चारणं करोति, एतत् सर्वं दृष्ट्वा वयं ज्ञातुं पारयामः शिक्षकस्य छात्रस्य पठनकौशलस्य विकासविषये। श्रवणं पठनं चैव ग्रहणात्मककौशलम्, अर्थात् श्रवणं पुनश्च पठनं कुत्र प्रचलति, अर्थात् ग्रहणकौशलं भवति। विषयग्रहणं भवतु अथवा भावग्रहणाय एव वयं श्रवणस्य पठनस्य व्यवहारं कुर्मः। अभिव्यक्तिनिमित्तं भाषणं लेखनं च चलन्ति। अनुसारं शिक्षकाः प्रतिक्रियां कुर्यात्। ये युवकलेखकाः सन्ति, ये प्रारम्भिकसमये लेखनं कुर्वन्ति, तेषां कृते शिक्षकाः किं करणीयं वा शिक्षकाणां दायित्वं किम्, अर्थात् कस्यचित् बालः अस्ति, सः नूतनरूपेण किमपि लिखति, तस्य प्रतिक्रियाम् अर्थात् तस्य वर्धनाय वयं किं कुर्मः। तैः कृतानां व्याकरणत्रुटीनां विस्तृतप्रतिपुष्टिं दत्वा कदापि न भवति, यतोहि त्रुटीनां विषये तु कदापि न वक्तव्यं। तैः सम्यक् कार्यं कृतम् इति प्रशंसां कृत्वा तेषां कृतिभ्य उद्धरणं कृत्वा विशिष्टं टिप्पणीं च दत्वा, एतद् भवितुम् अर्हति, यतोहि ते यत् किमपि कृतवन्तः तस्य चर्चां यदि वयं कुर्मः, ते सम्यक् रूपेण कुर्वन्ति इति वयं वदामः चेत् इतोपि ते किमपि अग्रे कर्तुं समर्थाः भवन्ति। ते यत् किमपि रचितवन्तः तस्य उदाहरणम् अन्यत्रापि स्थापयामः चेत् ते इतोपि लेखनम् इत्यादिकं कर्तुं समर्थाः भवन्ति। त्रुटीनाम् उपेक्षां कृत्वा, उपेक्षामपि कदापि न करणीयं कस्यचित्। कक्षायां तेषाम् उत्तमलेखनार्थं ससन्मानं कृत्वा, प्रारम्भिकसमये कदापि अत्यधिकं सम्मानमपि न दातव्यम्। अतः सम्यक् उत्तरं भवति, ते यत् किमपि रचितवन्तः तस्य रचनाम् कृति इत्यादि स्वीकृत्य वयं यदि विशिष्टं टिप्पणीं कुर्मः, सम्यक् अस्ति अथवा इतोपि किं करणीयम् इत्यादि विषये सूचयामः चेत् ते इतोपि अग्रे सम्यक् कार्यं कर्तुं समर्थाः भवन्ति। परवर्ती प्रश्नः अस्ति, अधुस्तनेषु किं भाषा अधिग्रहण अधिगमयोः मूलभूतं पार्थक्यं वर्तते। प्रवाह शुद्धता च, भाषायाः सामुख्यं, शुद्धता वेगः च, अग्रे अस्ति वेगः उच्चारणं च। एवं प्रकारेण चत्वारः विकल्पाः सन्ति। अत्र सम्यक् उत्तरं भवति द्वितीयविकल्पः एव, भाषायाः सामुख्यं। यतोहि भाषाग्रहणाय प्रवाह शुद्धता तु आवश्यकी भवति, शुद्धता वेगश्च आवश्यकी भवति, पुनश्च वेगः उच्चारणमपि आवश्यकं भवति। अतः अत्र सम्यक् उत्तरं भवति भाषायाः सामुख्यं। भाषायाः सामुख्यं, भाषायाः लक्ष्यम् इत्यादिकं किम् अस्ति, एतेषु विषयेषु अस्माकं चिन्ता कदापि न करणीया एव। मातृभाषायाः संसाधनरूपेण प्रयोगदृष्ट्या अधोलिखितेषु का उक्ति न समीचीना। एषा बालानाम् अधिगमे, चिन्तने, सम्प्रेषणे च साहाय्यं करोति। सम्यक् अस्ति एतत्, अशुद्धं नास्ति एव। तेषाम् अवबोधनप्रक्रियायां मातृभाषा गुणात्मकभूमिकां निर्वहति। एतदपि सम्यक् भवति, अर्थबोधनाय मातृभाषा गुणात्मकभूमिकां स्वीकरोति। शिक्षणविधीनां विस्तारार्थं मातृभाषा साहाय्यं करोति। एतदपि सम्यक् अस्ति, अत्यन्तं सरलरूपेण कञ्चित् विषयम् अवगन्तुम् अपि मातृभाषा सहायतां करोति। द्वितीयभाषायाः उपेक्षां कर्तुं मातृभाषा साहाय्यं करोति। एतद् अशुद्धं भवति, यतोहि अन्यभाषाणाम् अपि ज्ञानाय मातृभाषा अपि सहायतां करोति, किन्तु उपेक्षां कस्यापि न करोति। अग्रिमः प्रश्नः अस्ति, प्राथमिकस्तरे बालस्य भाषाविकासार्थं सर्वतो महत्त्वपूर्ण अस्ति व्याकरणस्य ज्ञानं, भाषा समृद्धवातावरणं, भाषायाः पाठ्यपुस्तकं, बालस्य आकलनं। प्राथमिकस्तरे बालस्य
भाषाविकासार्थं सर्वतो महत्त्वपूर्णं किम् अस्ति? ये उत्तरं जानन्ति सम्यक् उत्तरं ते वक्तुमपि अत्र अर्हन्ति एव। प्राथमिकस्तरे बालानां भाषाविकासार्थं वयं किं कर्तुं शक्नुमः? भाषासमृद्धवातावरणं, भाषानिमित्तं ईदृशी वातावरणम् आवश्यकं तादृशं वातावरणस्य वयं निर्माणं कर्तुं शक्नुमः। पत्राधानम् एकम् उदाहरणम् अस्ति। पत्राधानम् एकम् उदाहरणं भवति स्वतः आकलनस्य, शिक्षकाकलनस्य, उभयं स्वतः आकलनस्य, शिक्षकाकलनस्य च राज्य बोर्ड द्वारा आकलनस्य। पोर्ट्फोलियो कस्य उदाहरणं वर्तते? अत्र सम्यक् उत्तरं भवति शिक्षकाकलनस्य, उभयं स्वतः आकलनस्य, शिक्षकाकलनस्य एकम् उदाहरणं भवति। पत्रधानम् अत्र मूल्याङ्कं छात्राः स्वस्य कुर्वन्ति, पुनश्च शिक्षकैः अपि छात्राणां मूल्याङ्कनं भवति, तदेव अत्र उदाहरणं भवति। वर्गप्रहेलिका क्रीडा वर्धयति, अर्थात ग्रूप रूपेण यदा वयं प्रहेलिकां पाठयामः वा क्रीडां कुर्मः तदा छात्राणां किं वर्धनं भवति इति प्रश्नः अस्ति। शब्दकौशलं, लेखनकौशलं, शब्दज्ञानं, साहित्यिक अर्थं। श्रवणकौशलं तु न भवति, यतोहि श्रवणकौशलात् परमेव प्रहेलिकां वयं वक्तुम् अर्हामः, श्रवणकौशलं न। लेखनकौशलं सामूहिकरूपेण यदा क्रीडां कुर्मः तत्र लेखनस्य आवश्यकता नास्ति, अतः सम्यक् उत्तरम् अत्र भवति शब्दज्ञानम् इति। परवर्ती प्रश्नः, सम्भाषणकौशलस्य गतिविधेः आकलनसमये अधोलिखितेषु किं न आवश्यकम्? अर्थात् सम्भाषणं यदा चालयामः तदा किं न आवश्यकं भवति? ध्वनीनां शब्दज्ञानं, शब्दानाम् उच्चारणं, सन्दर्भे आगतानां शब्दानाम् उचितरूपेण प्रयोगः, शब्दकोशस्य उपयोगः, भाषणे स्पष्टता। अत्र वक्तुम् अर्हन्ति सम्भाषणकाले शब्दकोशस्य उपयोगः अर्थात् डिक्शनरी इत्यस्य आवश्यकता न भवति एव, अतः सम्यक् उत्तरं भवति तृतीयविकल्पः एव। अन्यं सर्वं ध्वनीनां सम्यक् रूपेण व्यवहारः, प्रत्येकशब्दस्य उच्चारणमपि सम्यक् भवेत्, पुनश्च सन्दर्भे ये शब्दाः आगच्छन्ति तेषामपि उचितरूपेण प्रयोगः अपि आवश्यकता अस्ति, भाषणे अपि स्पष्टता आवश्यकी भवति, किन्तु शब्दकोशस्य उपयोगः न करणीयः एव। भाषायाः अक्षरध्वनिसम्बन्धस्थापनाद्वारा पठनस्य अध्यापनम् अस्ति। भाषायाः अक्षरध्वनिसम्बन्धस्थापनद्वारा पठनस्य अध्यापनं भवति। प्रत्यक्षविधि, शाब्दिकविधि, समग्रभाषाविधि, आंशिकभाषाविधि। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्रापि अत्यन्तसरलः प्रश्नाः भवन्ति एव। अत्र सम्यक् उत्तरं भवति भाषायाः अक्षरध्वनि इत्यादीनां सम्बन्धस्थापनद्वारा अस्माकम् अध्यापनं भवति। शाब्दिकविधि यत् किं न भवति, अन्यं प्रत्यक्षविधिः चलति, समग्रभाषाविधिः भवति, आंशिकभाषाविधिः भवितुम् अर्हति, किन्तु शाब्दिकविधिः अत्र न भवति, अतः सम्यक् उत्तरम् अत्र भवति शाब्दिकविधिः इति। पाठ्यपुस्तकात् बहिर्गमनम् इत्युक्ते पाठ्यपुस्तकात् किञ्चित् वयं यदि बहिर्विषयं पाठयामः तदा किं भवति? पाठ्यपुस्तकं पूरकपाठनसामग्रीणां प्रबन्धनं, पाठ्यपुस्तकस्य उपेक्षां कृत्वा ततः बहिर्गमनं, पाठ्यपुस्तककेन्द्रितज्ञानं स्यात्, पाठ्यपुस्तकात् बहिर्गमनं कृत्वा छात्राणां भारम् अधिकं न वर्धयेत्। अत्र सम्यक् उत्तरं भवति प्रथमविकल्प एव। पाठ्यपुस्तकं पूरकपाठनसामग्रीणां प्रबन्धनम्, अर्थात् पाठ्यपुस्तकेन सह इतोपि ये पूरकतस्य सामग्रिणः सन्ति तेषां विषये किञ्चित् ज्ञानं छात्राणां भवेत्, तदर्थं कश्चन प्रयासः एव। परवर्ती प्रश्नः अस्ति, शिक्षकः तृतीयकक्षायाः विद्यार्थिनः एकम् अतिरिच्य आवरकम् अर्थात् एन्वलप् निर्मातुं निर्देशं ददाति। विद्यार्थी निर्देशस्य पालनं करोति, भाषाकक्षायाम् एवंविधः गतिविधिः साहाय्यं करिष्यति। लेखनकौशलविकासे, सम्भाषणकौशलविकासे, श्रवणकौशलविकासे, तेषां सर्जनात्मकायाः विकासे। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। तृतीयकक्षायाः कश्चन छात्रः एतद् एन्वलप् निर्मातुं यदा शिक्षकः निर्देशं ददाति तदा तस्य कीदृशस्य कौशलस्य विकासं भवति? अत्र सम्यक् उत्तरं भवति तृतीयविकल्पः, श्रवणकौशलस्य विकासः एव भवति। यतो एन्वलप् निर्माणेन सह अन्य कस्यचित् अपि सम्पर्कः नास्ति, लेखनकौशलस्य निर्माणं करणीयम् अत्र अस्ति, लेखनकौशलस्य आवश्यकता नास्ति, कथनस्य अपि आवश्यकता नास्ति, रचनायाः अपि आवश्यकता नास्ति एव, अतः सम्यक् उत्तरं भवति अत्र श्रवणकौशलस्य विकासे एव। एवं केचन प्रश्नाः अद्यतन आसीत् एव, आशा करोमि भवन्तः अपि सुखेन एतत् सर्वमपि अध्ययनं कृतवन्तः।
पुनश्च अग्रिमसमये वयम् अग्रिमसत्रे वयं मिलामः, तत्र इतोपि विषयेषु अपि चर्चां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि। सर्वेभ्यः नमस्कारः, धन्यवादः।